नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीं कृष्णपूजारतं मुनिं विश्वेशमिष्टदं वन्दे परिव्राट्चक्रवर्तिनं भवतु। इदानीम् अजन्तपुल्लिङ्गप्रकरणम् आरभते। अजन्तपुल्लिङ्गप्रकरणं तत्र प्रथमं सूत्रं वर्तते अर्थवदधातुरप्रत्ययप्रातिपदिकम् इति। अर्थवत् अधातुः अप्रत्ययः प्रातिपदिकम् इति चतुष्पदात्मकं सूत्रमिदम्। अर्थवत् अधातुः अप्रत्ययः प्रातिपदिकम् इति इदं सूत्रं चतुष्पदात्मकं सूत्रं वर्तते। सूत्रस्य सूत्रार्थः एवं भवति। तत्र अर्थवत् इत्यस्ति खलु, तस्य विग्रहवाक्यम् एवं वर्तते। अर्थः अस्य अस्ति इति अर्थवत् इति। अर्थः अस्य अस्ति इति अर्थवत् इति। तत्र शब्दस्वरूपम् इत्युच्यते। शब्दस्वरूपम् इति अर्थात् विशेष्यं कस्मिन् लिङ्गे कस्मिन् वचने भवति, विशेषणमपि तस्मिन्नेव वचने तस्मिन्नेव लिङ्गे भवितव्यम् इति नियमः। यथा इदानीं सर्पः इत्यस्ति। सर्पः कीदृशः सर्पः? कृष्णवर्णः सर्पः इत्युच्यते। इदानीं सर्पः इति पुल्लिङ्गः शब्दः एकवचने वर्तते चेत् तस्य विशेषणम् अपि कृष्णवर्णः सर्पः इति। तत्र कृष्णवर्णः इत्यपि किं कर्तव्यं? तस्मिन्नेव एकवचने एवं पुल्लिङ्गे एव प्रयोगः कर्तव्यः भवति विशेषणस्यापि। तद्वत् अत्रापि शब्दस्वरूपम् इत्यस्य विशेषणं वर्तते अर्थवत् इति। अतः शब्दस्वरूपम् इति नपुंसकलिङ्गे वर्तते इति कृत्वा अर्थवत् इति, न तु अर्थवान् इत्यर्थः भवति इत्यभिप्रायः। एवम् अधातुः इत्यस्ति। अधातुः इत्यस्य विग्रहवाक्यम् एवं भवति। न धातुः अधातुः इति। न धातुः अधातुः इत्यभिप्रायः। तथा च अस्य अभिप्रायः एवं भवति। क्रियापदं न भवितव्यम् इत्यभिप्रायः। अधातुः इत्यस्य न धातुः नाम क्रियापदं, न धातुः अर्थात् क्रियापदं न भवितव्यम् इत्यर्थः। एवम् अप्रत्ययः इत्यस्ति। अप्रत्ययः इत्यस्य विग्रहवाक्यम् एवं भवति। न प्रत्ययः अप्रत्ययः इति। न प्रत्ययः अप्रत्ययः इति अर्थात् प्रत्ययभिन्नम् इत्यर्थः। अर्थात् प्रत्ययं वर्जयित्वा अन्यम् एव स्वीकर्तव्यम् इति, अन्यदेव स्वीकर्तव्यम् इत्यभिप्रायः भवति। तथा च सूत्रार्थः इदानीम् एवं सम्पन्नः भवति। धातुं प्रत्ययं प्रत्ययान्तञ्च वर्जयित्वा अर्थवत् शब्दस्वरूपं प्रातिपदिकसंज्ञं स्यात् इति सूत्रार्थः भवति। तथा च क्रियापदं त्यक्त्वा एवं प्रत्ययं त्यक्त्वा प्रत्ययान्तञ्च त्यक्त्वा शब्दस्वरूपं, कीदृशं शब्दस्वरूपम्? अर्थवत् शब्दस्वरूपं प्रातिपदिकसंज्ञं प्राप्नोति इत्यभिप्रायः। तथा च इदानीम् अत्र अयं विशेषः। इदानीम् अर्थवत् शब्दस्वरूपम् इत्यस्ति। इदानीं कञ्चन शब्दं स्वीकुर्मः। डित्ता इति शब्दः वर्तते। डित्ता इति। डित्ता इत्यस्य अर्थः कः?
डित्त इत्यस्य अर्थः कः? नैव, डित् इति न उक्तवान् अहं। डित्थ इति महाप्राणतकारः, डित्था इति, डित्थ। अस्य अर्थः कः? अस्य अर्थः कः? न जानन्ति? एवं तर्हि डित्ता इत्यस्य अर्थः एव नास्ति भोः। सः एवमेव उक्तवान्, डित्ता इति शब्दस्य अर्थः एव नास्ति, अतः तस्य प्रातिपदिकसंज्ञा न भवति। कुतः? अर्थवत् शब्दस्वरूपम् एव प्रातिपदिकसंज्ञां प्राप्नोति। तथा च अस्य डित्ता इत्यस्य अर्थः नास्ति इति कृत्वा तस्य प्रातिपदिकसंज्ञा नास्ति। यदि इदानीं तिवारी महोदयः वर्तते, प्रतीक तिवारी इति तस्य नाम वर्तते, परन्तु यदि तस्य नाम प्रतीक इति त्यक्त्वा डित्त तिवारी इति वदामः, डित्त तिवारी इति यदि वदामः तर्हि डित्ता इति शब्दस्य अर्थः विद्यते। इदानीं कः अर्थः इत्युक्ते तिवारी महोदयः एव तस्य अर्थः डित्त शब्दस्य, तथा च अर्थवत् शब्दस्वरूपं भवति। यदा तस्य अर्थः नास्ति तदा अर्थवत् शब्दस्वरूपं न भवति, यदा तु तस्य अर्थः विद्यते तद् अर्थवत् शब्दस्वरूपं भवति। तथा च तादृशशब्दस्य यस्य कस्यापि नाम डित्त इति वर्तते चेत् तस्य प्रातिपदिकसंज्ञा भवति इत्यभिप्रायः। तथा च इदानीं किं भवति, अस्य डित्त इति शब्दः, सः शब्दः किं धातुः? सः धातुः वा? न। एवं प्रत्ययो वा? एवं प्रत्ययान्तं वा? किन्तु यस्य कस्यापि नाम विद्यते, अतः अर्थवत् शब्दस्वरूपं वर्तते इति कृत्वा धातुं प्रत्ययं प्रत्ययाञ्च वर्जयित्वा, अर्थात् धातुः न, एवं प्रत्ययः न, प्रत्ययान्तश्च न इति कृत्वा अर्थवत् शब्दस्वरूपं विद्यते इति कृत्वा डित्ता इति शब्दस्य प्रातिपदिकसंज्ञा वर्तते इत्यभिप्रायः। यः शब्दः वर्तते तस्य धातुः प्रत्ययः प्रत्यन्तं तस्य त्यक्त्वा ये शब्दः वर्तते तस्य प्रातिपदिकसंज्ञा भवति। सत्यं, समीचीनं समीचीनं। धातोः न भवति, धातोः किं प्रातिपदिकसंज्ञा न भवति, एवं प्रत्ययस्यापि प्रातिसंज्ञा न भवति। कुतः इत्युक्ते यदि धातोः अपि प्रातिपदिकसंज्ञा भवति चेत् इदानीं भू इति धातुः वर्तते, भूसत्तायाम् इति धातुः, परन्तु भू इति धातोः अपि यदि प्रातिपदिकसंज्ञा स्यात् तर्हि तस्योपरि अपि स्वादिप्रत्ययः स्यात्। सु औजस् अम् औक्षस् इत्यादि सूत्रं जानन्ति खलु, स्वादिप्रत्ययः। ते प्रत्ययाः तस्यापि स्यात्। कुतः? प्रातिपदिकसंज्ञा यस्य भवति तस्यैव एते प्रत्ययाः भवन्ति इति स्वौजसमौच्चष्टाभ्यां विस्ञेभ्यां व्यस्ञसिभ्यां व्यस्ङस् ओस् आम् ओं ओस् सुप् इति ङि ओस् सुप् इति सूत्रे प्रातिपदिकात् एते प्रत्ययाः स्युः इत्युक्तवन्तः। तथा च प्रातिपदिकसंज्ञा यदि भूधातोः अपि भवति चेत् तर्हि तस्यापि सुप्रत्ययः स्यात्। तथा च तिङ् प्रत्ययस्य अवकाशः नास्ति इति कृत्वा सुप्रत्यये सति भवति इत्यादि रूपं न स्यात्। अतः किं कर्तव्यं? धातुं त्यक्त्वा इति वक्तव्यम्। एवमेव प्रत्ययं वर्जयित्वा इति। प्रत्ययं वर्जयित्वा इति कुतः इत्युक्ते यदि प्रत्ययस्यापि प्रातिपदिकसंज्ञा स्यात् तर्हि सुप्रत्ययादुपरि सुप्रत्ययः स्यात्। सु इति प्रत्ययः वर्तते, तस्योपरि अपि सुप्रत्ययः स्यात्। कुतः? सु इति प्रत्ययस्यापि यदि प्रातिपदिकसंज्ञा भवति चेत् सौजसमौट् इति सूत्रेण सु इति प्रत्ययस्य उपरि प्रत्ययः भवति, तर्हि अनिष्टं रूपं सञ्जायते।
अवगतं वा? एवं प्रत्ययान्तञ्च वर्जयित्वा इति। यदि प्रत्ययान्तस्यापि प्रातिपदिकसंज्ञा भवति चेत्, उदाहरणार्थं रामः इत्यस्ति, रामः इति प्रत्ययान्तः खलु शब्दः, प्रत्ययान्तशब्दः, सुप्रत्ययान्तः शब्दः सः। यदि प्रत्ययान्तस्यापि एतद् भवति चेत्, अर्थात् प्रातिपदिकसंज्ञा भवति चेत्, तर्हि रामः इति यद्यपि सुबन्तः वर्तते, सुबन्तस्यापि सुप्रत्ययः स्यादित्यापत्तिः। एवं वा? अवगतं वा? अतः प्रत्ययं प्रत्ययान्तञ्च वर्जयित्वा इति व्याख्यानं कर्तव्यं। यद्यपि सूत्रे तावत् प्रत्ययं वर्जयित्वा इत्येव उक्तवन्तः, प्रत्यय अर्थात् प्रत्ययं वर्जयित्वा इति, प्रत्ययान्तं वर्जयित्वा इति नास्ति। तथापि कश्चन नियमः वर्तते व्याकरणशास्त्रे, प्रत्ययग्रहणे तदन्तग्रहणम् इति नियमः। कः नियमः? प्रत्ययग्रहणे तदन्तग्रहणम् इति नियमः। जानन्ति वा? प्रत्ययग्रहणे अर्थात् यत्र कुत्रापि प्रत्ययस्य ग्रहणं कुर्वन्ति चेत् तत्र तदन्तस्यापि ग्रहणं कर्तव्यम्। अर्थात् प्रत्ययान्तं वर्जयित्वा इत्यपि व्याख्यानं कर्तव्यम् इत्यभिप्रायः। तथा च प्रत्ययान्तञ्च वर्जयित्वा अर्थवत् शब्दस्वरूपं किं भवति? प्रातिपदिकसंज्ञं भवति, प्रातिपदिकसंज्ञं प्राप्नोति इत्यर्थः इति। एवं सूत्रार्थः। अस्य डित्ता इत्यादिकम् उदाहरणं भवति इति। अवगतं वा? भवतु। अद्य इदमेकमेव सूत्रम् अलम्। श्वः आरभ्य किञ्चित् अधिकानि सूत्राणि करोमि। भवतु। श्वः चिन्तनं वदतु एतस्य। प्रातःकाले यदि शक्यते चेत् वदन्तु, नो चेत् रात्रौ वदन्तु। यदि एकस्य वा एको वा द्वौ वा चिन्तनं वक्तुं शक्यते प्रातःकाले। 7 अहं लिङ्क् मध्ये आगच्छामि। भवतु। श्वः मिलामः। शुभरात्रिः। हरये नमः। भवतु।